Hare Krishna everyone. Here is a thrilling challenge for all of you. I am going to recite 11 random shlokas from Bhagavad Gita. Your task is to guess the chapter number and shloka number and mention it in the comment section. The first 5 correct answers will go on to receive Bhagavad Gita as a special gift. Let's start. Dehinosmin yata dehe kaumaram yavanam jara tata dehantara praptir dhirastatra namuhyati. ब्रह्मभुवनालोक पुनरावर्तिनो अर्जुन मां पेक्षित कौन्तेय पुनर्जन्मना विद्यते मात्रा स्पर्शास्तु कौन्तेय शीतोष सुख दुःखदाः आगमापायिनो नित्यस्तां प्रतीक्षस्व भारत यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुःखिता धर्म संस्थापनार्थाय संभवामि युगे युगे भोक्तरामिद्न तपसां सर्वलोक महेश्वरं सुहृदं सर्वभूतानां नातो मां शान्तिं दशति बहुनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वसुदेव सर्वमिति सा महात्मा सुदुर्लभः पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतम् अश्नामि प्रयतात्मनः अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् विद्या विनय संपन्ने ब्राह्मणे कविहस्तिने सुनी चैव सुपाठे च पंडिता समदर्शिनः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. Thank you very much. I hope you are going to win this challenge and receive Bhagavad Gita as a gift. Hare Krishna.